श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री अभीतिस्तवः। अभीतिरिह यज्जुषां यदवधीरितानां भयम् भयाभयविधायिनो जगति यन्निदेशे स्थिताः तदेतदधिलङ्घित दृहिणशम्भुशक्राधिकम् रमासखमधीमहे किमपि रङ्गदुर्यम् महः। अभीतिरिह यज्जुषां यदवधीरितानां भयम् भयाभयविधायिनो जगति यन्निदेशे स्थिताः तदेतदधिलङ्घित दृहिणशम्भुशक्रादिकम् रमासखमधीमहे किमपि रङ्गदुर्यम् महः। दयाशिशिरिताशया मनसि मे सदा जागृयुः श्रियाद्युषितवक्षस श्रितमरुद्वृधा सैकताः जगद्धुरितगस्मरा जलति डिम्बडम्ब स्पृशः सकृत्प्रणतरक्षण प्रतितसंविधः संविदः यदध्यमित बुद्धिना बहुलमोहभाजा मया गुणग्रथितकायवाङ् मनसवृत्तिवैचिद्यतः अतर्कितहिताहित क्रमविशेषमारभ्यते तदप्युचितमर्चनम् परिगृहानरङ्गेश्वर मरुत्तरणिपावक त्रिदशनाथकालादयः स्वकृत्यमधिकुर्वते त्वदपराधतो बिभ्यतः महत् किमपि वज्रम् उद्यतम् इवेति यत् श्रूयते तरत्यनग तद्भयम् यैह तावकस्तावकः भवन्तमिह यस्वधि नियतचेतना चेतनम् पनायति नमस्यति स्मरति वक्ति पर्येति वा गुणम् कमपि वेत्ति वा तव गुणेश गोपायितुः कदाचन कुतश्चन क्वचन तस्य न स्याद्भयम् स्थिते मनसि विग्रहे गुणिनि धातु साम्ये सति स्मरेद किल देहिनम् यैह जातु चित्वामजम् तयैव खलु सन्तया तमथ दीर्घनिद्रावशम् स्वयं विहित संस्मृतिर्नयसि धाम नैश्रेयसम् रमादयितरङ्गभू रमण कृष्ण विष्णो हरे त्रिविक्रम जनार्दन त्रियुगनाथ नारायण इतीव शुभदानि यः पठति नामधेयानि ते न तस्य यमवश्यता नरकपात भीति कुतः कदाचिदपि रङ्गभू रसिक यत्र देशे वशी त्वदेकनियताशयस्त्रिदश वन्दितो वर्तते तदक्षत तपोवनम् तव च राजधानी स्थिरा सुखस्य सुखमास्पदम् सुचरितस्य दुर्गम् महत् त्रिवर्गपथवर्तिनाम् त्रिगुणसङ्घनोद्योगिनाम् द्विषत्प्रमथनार्थिनाम् अपि च रङ्गदृश्योदयाः स्खलत्समयकातरी हरणजागरूका प्रभो करग्रहण दीक्षिता कैव तेन दिव्या गुणाः बिभेति भवभृत्प्रभो द्वदुपदेश तीव्रौषधात् कदत्वरस दुर्विषे बलिशभक्षवत् प्रीयते अपत्य परिहारधि विमुखमित्थमाकस्मिकी तमप्यवसरे क्रमादवति वत्सला त्वद्धया अपार्थ इति निश्चितः प्रहरणादियोगस्तव स्वयं वहसि निर्भयस्तदपि रङ्गपृथ्वीधर स्वरक्षणमिवाभवत् प्रणतरक्षणम् तावकम् यथार्थ परमार्थविन्नियतमन्तरात्मेति ते लकिष्ट सुख संगदै स्वकृत कर्म निर्वर्तितैः कलत्र सुत सोदरानुचर बन्धु सम्बन्धिभिः धन प्रभृतिकैरपि प्रचुर भीति भेदोत्तरैः न बिभ्रति धृतिम् प्रभो त्वदनुभूति भोगार्तिनः न वक्तुमपि शक्यते नरक गर्भवासादिकम् वपुश्च बहुधातुकम् निपुण चिन्तने तादृशम् त्रिविष्टपमुखम् तथा तव पदस्य देतीपतः किमत्र न भयास्पदम् भवति रङ्गपृथ्वीपते भवन्ति मुखभेदतो भयनिधानमेव प्रभो शुभाशुभ विकल्पिता जगति देशकालादयः इति प्रचुर साध्वसे मयि दयिष्यसे त्वम् न चेत् कयित्थमनुकम्पिता त्वदनुकम्पनीयश्च कः
सकृत्प्रपधन स्पृशामभयदाननित्यव्रती न च द्विरभिभाषसे त्वमिति विश्रुतस्वोक्तितः यतोक्तकरणं विदुस्तव तु यातु दानादयः कथं विततमस्तु तत्कृपण सार्वभौमे मयि अनुक्षणसमुत्थिते दुरितवारिधौ दुस्तरे यदि क्वचन निष्कृतिर्भवति सापि दोषा विला तदित्तमगधौ मयि प्रतिविधानमाधीयताम् स्वबुद्धिपरिकल्पितं किमपि रङ्गदुर्यत्वया विषाद बहुलादहं विषयवर्गतो दुर्जयात् बिभेमि वृजिनोत्तरस्त्वदनुभूति विच्छेदतः मया नियतनाथ वा नयमिति त्वमर्थापयन् दयाधन जगत्पते दयितरङ्ग संरक्ष माम् निसर्गनिरनिष्टता तव निरंहस श्रूयते ततस्त्रियुगसृष्टिवद्भवति संहृतिः क्रीडितम् तथापि शरणागत प्रणयभङ्गभीतो भवान् मदिश्च मिह यद्भवेत् किमपि मास्म तज्जीहपत् कयादु सुतवाय सद्विरत पुङ्गव द्रौपदी विभीषण भुजङ्गम व्रजगणाम्बरीशादयः भवत्पदसमाश्रिता भयविमुक्तिमापुर्यथा लपेमहि तथा वयं सपदि रङ्गनाथ त्वया भयं शमय रङ्गदामनि अनितराभिलाष स्पृशाम् श्रियं बहुलय प्रभो श्रितविपक्षमुन्मूलय स्वयं समुदितं वपुस्तव निशामयन्तः सदा वयं त्रिदश निर्वृतिं भुवि मुकुन्द विन्देमहि श्रियः परिबृढे त्वयि श्रितजनस्य संरक्षके सतद्भुतगुणो दथा विधि समर्पितोऽयं भरः प्रतिक्षणमतः परं प्रथय रङ्गधामादिषु प्रभुत्वमनुपादिकं प्रतितहेतिभिर्हेतिभिः कलिप्रणितिलक्षणैः कलितशाक्यलोकायतैः तुरुष्कयवनादिभिर्जगति जृम्भमाणं भयम् प्रकृष्ट निजशक्तिभिः प्रसभमायुधैः पञ्चभिः क्षितित्रिदश रक्षकैः क्षपय रङ्गनाथ क्षणात् दिति प्रभवदेहभित् दहन सोम सूर्यात्मकम् तमः प्रमथनं प्रभो समुदितास्त्रबृन्दं स्वतः स्ववृत्तिवशवर्तित त्रिदश वृत्तिचक्रं पुनः प्रवर्तयतु धाम्निते महति धर्मचक्रस्थितिम् मनुप्रभृतिमानिते महति रङ्गधामादिके धनुप्रभवधारुणैर्दरमुदीर्यमाणं परैः प्रकृष्टगुणकश्रिया वसुधया च सन्दुक्षितः प्रयुक्तकरुणो दधिक् प्रशमयस्व शक्त्या स्वयम् भुजङ्गमविहङ्गम प्रवर सैन्यनाथाः प्रभो तथैव कुमुदादयो नगर गोपुरद्वारपाः अचिन्त्य बलविक्रमा स्वमिव रङ्गसंरक्षकाः जितं त इति वादिनो जगदनुग्रहे जाग्रतुः विधिस्त्रिपुरमर्दनस्त्रिदश पुङ्गवः पावकः यमप्रभृतयोऽपि यत् विमदरक्षणेन क्षमाः रिरक्षिषदि यत्र च प्रतिभयं न किञ्चित् क्वचित् स नः प्रतिभटान् प्रभो समय रङ्गदामादिषु सकैठवतमो रविर्मधुपरागजज्ञामरुत् हिरण्यगिरिधारणस्त्रिटितकालनेमिद्रुमः किमत्र बहुना भजत् भवपयोधिमुष्टिन्धयः त्रिविक्रम भवत्क्रम क्षिपतु मंशुरङ्गद्विषः यति प्रवर भारती रसभरेण नीतं वयः प्रफुल्ल फलितं शिरः परमिह क्षमं प्रार्थये निरस्तरिपु सम्भवे क्वचन रङ्गमुख्ये विभो परस्परहितैक्षिणां परिसरेषु मां वर्तय प्रबुद्ध गुरुवीक्षण प्रतित वेङ्कटेशोद्भवाम् इमामभयसिद्धये पठत रङ्गभर्तुस्तुतिं भयं त्यजत भद्रमित्यभिददत्सवः केशवः स्वयं गणगृणानिधिर्गुणगणेन गोपाय
गोपायति प्रबुद्धगुरुवीक्षण प्रतित वेङ्कटेशोद्भवाम् इमाम् अभयसिद्धये पठतरङ्गभर्तुस्तुतिम् भयम् त्यजत भद्रमित्यभिददत् स वः केशवः स्वयम् घनघृणानिधिर्गुणगणेन गोपायति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्त महादेशिकाय नमः।